अभिवादये, अहमस्मि संजय दत्त सती, अत्र भवतां भवतीनाञ्च स्वागतं डीडी न्यूज वार्ता प्रसारणेस्मिन्। अथ वार्ताः। देशे रक्षा सज्जता सामग्री क्रयण सम्बद्ध प्रकरणे ऐदं प्राथम्येन वायुसैन्य प्रमुख स्तरीय अधिकारी निगडितः। अगस्ता वेस्टलैंड उदग्रयान क्रयण प्रवञ्चनायां सीबीआई अभिकरणेन पूर्व वायुसैन्य प्रमुखेन एसपी त्यागिना समेताः त्रयो जनाः निगडिताः। विमुद्रीकरणस्य अनन्तरं कृष्णधनस्य श्वेतीकरणाय प्रयतमानानां जनानां मनोरथान् निष्फलीकर्तुम् आयकर विभागेन अभियानं त्वरया प्राचाल्यते। विभागेन शुक्रवासरे दिल्ल्यां चांदनीचौकस्थे एक्सिस बैंक शाखायां सहसान्वेषणं कृत्वा तथोक्ततया चतुश्चत्वारिंशत् जालबैंकलेखाः अभिज्ञाताः। आमान्यते यत् याः लेखाः निरीक्ष्यन्ते तासु शतकोटिप्रायाणि रूप्यकाणि स्थापितानि सन्ति। एतद्धि एकमासाभ्यन्तरे एव एक्सिस बैंके द्वितीय सहसान्वेषणं जातमस्ति। प्रधानमंत्री श्री मोदी विगत गुजरात्र यात्रायां मधुमक्षिकाणां मधुत्पादे सबलं कृषकान् प्रेरितवान् आसीत्। अमुना वक्तव्यमिदं आदिवासी बाहुल्य क्षेत्रे दाहोदे प्रोक्तमासीत्। प्रधानमन्त्रिणः इदं आह्वानं बनासकांठा क्षेत्रस्य कृषकैः समाह्वानत्वेन स्वीकृतम्। एतदेव दिग्गोचरीकृत्य प्रधानमन्त्री अद्य डिसाया मधुत्पादस्य लोकार्पणं करिष्यति। युगपदेव प्रधानमन्त्री अद्य एशिया द्वीपस्य बृहत्तम दूधडेरी इति दुग्धोत्पादन केन्द्रे 50-300 कोटि रूप्यकैः विनिर्मितं पनीर संयन्त्रमपि लोकाय अर्पयिष्यति। ततश्च श्रीमोदी एकां बृहत्तमीं जनसभां सम्बोधयिष्यति। संसदः शीतकालानां सत्रं विगतः 16 दिवसेभ्यः केवलं कोलाहलाचरणस्य साक्षीभूतमस्ति। नैकानि लम्बितकार्याणि लम्बितान्येव वर्तन्ते। प्रतिदिनं कोटिशो रूप्यकाणि विना कार्यं विनाश्यन्ते। सम्प्रति अस्य सत्रस्य केवलं दिनत्रयम् अवशिष्टमस्ति। अस्यां लम्बितविधेयकानाम् अभ्युपगमनस्य सम्भावना अतीव न्यूना प्रतिभाति। विपक्षिदलानि संसदि विमुद्रीकरण प्रसंगे चर्चाकरणात् पलायन्ति दृश्यन्ते, परं सञ्चारमाध्यमेषु तेषां जल्पना विवर्धते। प्रशासनेन अपि विपक्षिणां प्रत्येक प्रश्नानां उत्तरं प्रदीयते। अत्रान्तरे निरन्तरं संसदो बाधाकारणेन जनहित विधेयकानि लम्बितान्येव वर्सन्ति। सम्प्रति द्रुतवार्ताः। केन्द्रीय खाद्यापूर्ति मन्त्री रामविलास पासवान ब्रूते यत् देशे गोधूमस्य किञ्चिदपि नैयून्यं नैव वर्तते, किन्तु गोधूम आयात शुल्के नैयून्यस्य कारणं भाविन्यामपि गोधूम मूल्यस्य नियन्त्रणं वर्तते। देशे मुद्रापत्र रहितार्थ व्यवहाराय आंकिकीय वित्त व्यवहारस्य प्रयासः सम्प्रति सफली भवन्निवा लक्ष्यते। देशे गतसप्ताहादारभ्य आंकिकीय वित्त व्यवहारस्य प्रचुर प्रयोगः दरीदृश्यते। वित्तमन्त्रिणा अरुण जेटलिना डायरेक्टोरेट आफ रेवेन्यू इंटेलिजेंस इत्यस्य स्थापना दिवस समारोहं सम्बोधयता अविदत्तं यत् प्रशासनं देशे आंकिकीय वित्त व्यवहाराय पूर्णतः प्रयतते। वित्त राज्य मंत्री अर्जुन राम मेघवाल प्लास्टिक मुद्राणां विषये भासमानः प्रत्यपादयत् यत् जाल मुद्राणां समापनाय प्लास्टिक मुद्रा अतिशय सहायिका सेत्स्यति। रक्षामन्त्रिणा मनोहर पर्रिकरेण ममता बनर्जिने पत्रं विलिख्य प्रोक्तं यत् सः सैन्यबलस्य राजनीतिकरणेन अतीव आहतोऽस्ति। ध्येयमस्ति यत् विगत दिनेषु ममता बनर्जिना बंगाले सैन्योपस्थितौ गभीरा रोपाः रोपिताः आसन्। अण्डमान निकोबार द्वीप समूहे चक्रवाते कष्टापन्नाः समेपि पर्यटकाः सुरक्षापूर्वकं समुद्धारिताः। अत्रान्तरे झञ्झावातोऽपि साम्यतीवानुमीयते, किन्तु तत्रत्येषु तटीय क्षेत्रेषु वृष्टिः समारब्धास्ति। सूचना प्रसारण मंत्री वेंकैया नायडू ब्रूते यत् प्रशासनं शीघ्रमेव नूतन संचार नीतिं समानेष्यति, यस्यां संचारस्य सर्वविध रणनीतिक पक्षाः अपि समावेक्ष्यन्ते। वियतनाम राष्ट्रीय असेम्बली इत्यस्य अध्यक्षा एन गुयेन थी किम एन गान वर्या प्रधानमन्त्रिणा श्री मोदिना साकं समभाषत। इयं सम्प्रति भारत यात्रायां समागता अस्ति। यात्रायाः उद्देश्यं देशद्वयस्य मध्ये द्वैपाक्षिक सम्बन्धानां परिष्कारः अस्ति। सघन कुज्झटिका विवर्धमानं शैत्यं च विनाशलीलां प्रदर्शयतः। यत्र कुज्झटिका कारणेन मार्गीय दुर्घटनासु जनद्वयं मृतं, तत्रैव रेल प्रशासनेनापि दिल्ल्यां कतिपय रेल यानानि निरस्तीकृतानि।
मुम्बय्याम् आयोज्यमाने भारत इंग्लैण्डयोः क्रिकेट निकष द्वन्द्वे द्वितीय दिवसीय खेलावसान पर्यन्तं भारतेन एकस्य क्रीडकस्य हानौ षट्चत्वारिंशदुत्तर एकशतं धावनांकाः समर्जिताः। डीडी न्यूज दर्शकाः सविनयं ज्ञाप्यन्ते यत् वार्तावली इति संस्कृत साप्ताहिक कार्यक्रमस्य प्रसारणम् अद्य सायं सप्तवादने भविष्यति। एतस्य च पुनः प्रसारणं रविवासरीय माध्याह्ने सार्धद्वादशवादने भविता। भगवद्गीता या ही समस्त विश्वाय मार्ग प्रदर्शिका। The message of Bhagavad Gita is essentially based on universal spiritual principles, which means they can be applied by anyone. गत्वा किंचित् दूरं गच्छति, विरमति स्थित्वा किंचित् तिष्ठति। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।